श्रीमन्त्रराज शिवस्तोत्रम् सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं। योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं। तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं। वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तीनां नरकार्णवतारणम्। आशुतोषं प्रसन्नास्यं करुणामयसागरम्। हिमचन्दनकुन्देन्दो कुमुदाम्भोजसन्निभम्। ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहम्। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकम्। जलरूपमग्निरूपं च आकाशरूपमीश्वरम्। वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया। भक्तजीवनमीशं च भक्तानुग्रहकारकम्। वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसः परम्। व्याघ्रचरमाम्बरधरं वृषभस्थं दिगम्बरं। त्रिशूलपट्टिशधरं संमितं चन्द्रशेखरम्। इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः। प्रणमच्छङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने। कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः। स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः। संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुं। गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः। अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतम्। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिम्। स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः। मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम्। यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज। तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते। अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः। अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः। बुद्धिं विद्यां च लभते गुरूपदेशमात्रतः। कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः। ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः। इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां। नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम्। पार्षत्प्रवरो भूत्वा सेवते तत्र शङ्करम्। यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा।
बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदा मीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दो कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपं च आकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसः परं व्याघ्रचरमाम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं संमितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमः शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतम् कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिम् स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम् यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम् पार्षत्प्रवरो भूत्वा सेवते तत्र शङ्करम् यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं
ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदा मीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दो कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपं च आकाशरूपमीश्वरम् वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशाना महोवाङ्मनसः परम् व्याघ्रचरमाम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं संमितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमच्छङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेत् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः सम्यतश्च हविष्याशे प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम् यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरूपदेशमात्रतः कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षत्प्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदा
मीड्यं सिद्धगणैर्वरेः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरम् हिमचन्दनकुन्देन्दो कुमुदाम्भोजसन्निभम् ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहम् विषयाणां विभेदेन बिभ्रन्तं बहुरूपकम् जलरूपमग्निरूपं च आकाशरूपमीश्वरम् वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकम् वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसः परम् व्याघ्रचरमाम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं संमितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमः शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतम् कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिम् स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम् यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम् पार्षत्प्रवरो भूत्वा सेवते तत्र शङ्करम् यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरेः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरम् हिमचन्दनकुन्देन्दो
कुमुदाम्भोजसन्निभम् ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहम् विषयाणां विभेदेन बिभ्रन्तं बहुरूपकम् जलरूपमग्निरूपं च आकाशरूपमीश्वरम् वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकम् वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसः परम् व्याघ्रचरमाम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं संमितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमच्छङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेत् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुम् गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतम् कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिम् स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम् यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरूपदेशमात्रतः कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम् पार्षत्प्रवरो भूत्वा सेवते तत्र शङ्करम् यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदा मीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दो कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपं च
आकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसः परं व्याघ्रचरमाम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं संमितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमः शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम् यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरूपदेशमात्रतः कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षत्प्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरम् हिमचन्दनकुन्देन्दो कुमुदाम्भोजसन्निभम् ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहम् विषयाणां विभेदेन बिभ्रन्तं बहुरूपकम् जलरूपमग्निरूपं च आकाशरूपमीश्वरम् वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च
भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशाना महोवाङ्मनसः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिशधरं संमितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमः शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेत् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतम् कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिम् स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम् यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरूपदेशमात्रतः कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम् पार्षत्प्रवरो भूत्वा सेवते तत्र शङ्करम् यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदा मीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दो कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपं च आकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशाना महोवाङ्मनसः परं व्याघ्रचर्माम्बरधरं
वृषभस्थं दिगंबरं त्रिशूलपट्टिशधरं संमितं चंद्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमः शंकरं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेत् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्याशे प्रणम्य शंकरं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम् यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शंकरस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किंचिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरूपदेशमात्रतः कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शंकरस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नाना प्रकार धर्मं च यात्यन्ते शंकरालयं पार्षत्प्रवरो भूत्वा सेवते तत्र शंकरं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् सौतिर्वाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदा मीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दो कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपं च आकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसः परं व्याघ्रचरमाम्बरधरं वृषभस्थं दिगंबरं त्रिशूलपट्टिशधरं संमितं चंद्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमः शंकरं भक्त्या
दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद् भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिम् स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम् यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचित् बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्म दुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयम् पार्षत्प्रवरो भूत्वा सेवते तत्र शङ्करम् यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् श्रीब्रह्मवैवर्ते महापुराणे ब्रह्मखण्डे सौतिशौनकसंवादे मन्त्रराजशिवस्तोत्रम् श्रीशिवार्पणमस्तु। ॐ श्रीशिवाय नमः।